डैली तेलुगु वीडियोस की स्वागतम। ओम शिवाय विष्णु रूपाय शिव रूपाय विष्णुवे नमः। मा चैनल विडुदल चेसे अन्नी वीडियोल नोटिफिकेशन मीकु रावालंटे मा चैनल की सब्सक्राइब चेसी बेल आइकॉन क्लिक चेयंडी। भक्ति विश्वासालतो लक्ष्मीनारायण मंत्रालनु पठिंचडं नाम जपन चेयडं चेस्ते अन्नी कोरिकलु नेरवेरुतायि। इतर पद्धतुल द्वारा साधिंचलेनि दैवानुग्रहान्नि सुलभंगा अंदरू संपादिंचुकोवडानिकि मन ऋषुलु पंडितुलु బీజాక్షరాలను మంత్రాలతో సంధానం చేసి ఇవి చదివిన వాళ్ళకి వాళ్ళకి తెలియకుండానే సత్ఫలితాలు కలిగే వరాన్ని ప్రసాదించారు. అథర్వ రహస్యం అనే గ్రంథంలోని ఉత్తరఖండంలో శ్రీ భృగుమహర్షి కృత నారాయణ హృదయం ఎంతో అద్భుతమైనది. ఇది చదివిన వాళ్లకు అన్ని సంపదలను ప్రసాదించడమే కాకుండా ధర్మపరమైన అన్ని కోరికలను నెరవేరుస్తుంది. ఈ స్తోత్రాన్ని వేద పండితులు కలగ రామకృష్ణ శర్మ గారు వేదోక్తంగా పఠించారు. వీరు రాజమండ్రిలో కామేశ్వరి పీఠం నిర్వహిస్తున్నారు. వీరికి మా ఛానల్ తరఫున కృతజ్ఞతలు తెలియజేస్తున్నాం. ఓం శ్రీ మహాగణాధిపతయే నమః శ్రీ మహాసరస్వత్యై నమః శ్రీ గురుభ్యో నమః హరిః ఓం. నారాయణ హృదయం. ఓం अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्टुप्छन्दः लक्ष्मीनारायणो देवता श्रीमन्नारायणप्रीत्यर्थे नारायणहृदयस्तोत्रपारायणे विनियोगः. ध्यानम् उद्यादादित्यसङ्काशं पीतवाशं चतुर्भुजम् शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं. त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्दभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुं तत्रत्यं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गम् लक्ष्मीनारायणाख्यं सरसि जनयनं सन्ततं चिन्तयामि. ॐ अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्रीमन्नारायणो देवता नारायणप्रीत्यर्थे नारायणहृदयजपे विनियोगः. ॐ नारायणः परं ज्योति आत्मा नारायणः परः नारायणः परब्रह्मा नारायण नमोऽस्तु ते. नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते. नारायणः परं धाम ध्यानन्नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते. नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते. नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते. रविन्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते. नारायण उपस्या स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते. नारायणः परं मुख्य सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धि नारायण नमोऽस्तु ते. नारायणत्वमेवासि दहराख्ये हृदि स्थितः प्रेरितः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम मन्मायामोहितं विश्वं त्वयैव परिकल्पितं
तदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यन्न हि जानामि पालकं पुण्यवर्धनं यावत्सांसारिको भागो नमस्ते भावबोधक तस्माद्विधो भवेत्तव सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूनान्तमग्रणी दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टश्चे न स्यात्तव दयालुत आमयो वानस्पृष्टश्चे धौषधस्य वृधोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृग् पदन्यः कोऽत्र पापेभ्यः स्त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं जपेत्सङ्कल्पितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्दो मादिकं कुर्यात् एतत्सङ्कलितं शुभम् एवं मध्ये द्विवारेण जपेत्सङ्कलितं शुभं लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत्प्रकाशितं सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत्सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिविस्पुरा। लक्ष्मीहृदयप्रोक्तेन विधिनाशाधयेत् सुधीः तस्मात् सर्वप्रयत्नेन साधयेद्गोपयेत् सुधीः। यत्रैतत्पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपिशाचभेताळ भयन्नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत्साधयेत्सुधैः। गोपनात्साधनाल्लोके धन्यो भवति तत्त्वतः। इत्यथर्वणरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णं एतत् पारायणफलं श्रीमन्नारायणपादारविन्दार्पणमस्तु। ओं तत्सत्। మీకు ఈ వీడియో నచ్చినట్లయితే మరిన్ని వీడియోలకై మా ఛానల్ డైలీ తెలుగు వీడియోస్కి సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ క్లిక్ చేయండి। దీనివల్ల మేము విడుదల చేసే అన్ని వీడియోల నోటిఫికేషన్ మీకు వస్తుంది। మేము ఈ మధ్యనే విడుదల చేసిన దత్తాత్రేయ స్తోత్రం వీడియోను కూడా చూడండి। మరొక వీడియోలో మరికొన్ని ఆధ్యాత్మికమైన విషయాల గురించి తెలుసుకుందాం। థ్యాంక్స్ ఫర్ వాచింగ్।